ओम श्री गुरुभ्यो नमः। ओम श्री परमात्मने नमः। अथ गीताध्यानम्। पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं। नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दाय तवत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं। भीष्मद्रोणतडा जयत्रदजला कान्तदारनीलोत्पला शल्यग्रावहति कृपेण वगनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमगतरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनति कैवर्तः केशवः। पाराशर्वस्य सरोजममलं गीतार्थगन्धोद्घटम् नानाज्ञानककेसरं हरिकथा सम्बोधना बोधितम्। लोके सज्जन षट्पदैरहरः पेपीयमानां मुदा भूयात् भारत पंकजं कलिमल प्रध्वंसिनः श्रेयसे। मूकं करोति वाचालं पंगुल्लङ्घ्यते गिरिं यत्कृपातमहौ वन्दे परमानन्दमाधवम्। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णोपदमवाप्नोति भयशोकादिवर्जितः। गीताध्यानशीलस्य पारायणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च। मलनिर्मोचनं पुंसां जलस्नानं दिने दिने चकृद्गीताम्बसि ध्यानं संसारमलनाशनम्। गीतासु गीता कर्तव्या किन्मये शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृता पाराङ्कृतः सर्वस्वं विष्णोर्वक्त्राद्विनिसृतं। गीता गङ्गोत्तगं बीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषदो गावः दोग्धा गोपालनन्दन पार्थो वत्स सुधीर्भोक्ता दुःखं गीतामृतम् अगत्। एकं शास्त्रं देवकी पुत्र गीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकन्तस्य देवस्य सेवा।
शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थितगणेन मनसा पश्यन्ति ये योगिनः यस्यान्तन्न विदुःसुरासुरगणा देवाय तस्मै नमः इति गीता ध्यानं सम्पूर्णम्। ओम श्री परमात्मने नमः। अथ प्रथमोऽध्यायः अर्जुन विषाद योगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेदायुयुत्सवः मामकाः पाण्डवाश्चैव किव कुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा पाण्डवानीकं व्यूढन् दुर्योधनस्तथा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणामाचार्यमगदीचमूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासाः भीमार्जुन समायुधि युयुधानो विराडश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजस्य वीर्यवान् पुरुजित् कुन्दिभोजश्च शैप्यश्च नरपु एव महारथाः अस्माकं तु विशिष्टाये तान्ति बोधद्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् प्रमीमिते भवान् भीष्मश्च कर्णश्च कृपश्च स्मिति संजयः अश्वत्थामा विकर्णश्च सौमदत्तिस्थितदैव च अन्ये च बहवन् शूराः मदर्थे त्यक्ष्य जीविताः नानाशस्त्रः प्रहराणाः सर्वे युद्धविशारदाः अपर्याप्तं तस्माकं फलं भीष्माभिरक्षितं पर्यापतन्त्विदगमे तेषां फलं भीमाभिरक्षितम् आयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य संज्ञनयन् हर्षं गुरुवृद्धः पितामहः सिंहनादौ विनद्योचेहि शङ्गन् तद्मौ प्रतापवान्
ततः शङ्गाश्च बेर्यश्च पणवानगगोमुखाः सहसैव्याभ्यहन्यन्त सशब्दस्तु मलोभवत् ततः श्वेतैर्हृप्यैर्युक्ते महति सन्यन्तने स्थितौ माधव पाण्डवश्चैव दिव्यौ शङ्गौ प्रदद्मधुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं तद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृतराष्ट्रयुम्नो विराडश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वश्च प्रतिवीपते सौभद्रश्च महाबाहुः शङ्गान्तद्मुः पृथक् सघोषोदात्तराष्ट्राणां हृदयादिव्यधारयत् न पश्य पृथिवी चैव तुमुलोऽभ्यनुनादयन् अत व्यस्वस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृते शस्त्रसम्पादे धनुरुद्यम्य पाण्डवः ऋषिकेशं तथा वाक्यं मिदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमोऽच्युत यावदेतान्त्रिनिरीशेषं योद्धुघामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहं ययदेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उपाच पार्थ पश्चैयादान् समवेदान् कुरूनिति तत्रापश्यत् स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वशीरान् सुहृदश्चैव सेनयोरुभयोरपि तान् संक्ष्य स कौन्तेयः सर्वान् बन्धून् वस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं
सीतन्दन्ति मगात्राणि मुगञ्च परिशुच्यति वेपदुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसदे हस्तात् चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमदीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राजेन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन् राज्यं भोगाः सुखानि च त इमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाश्वशुरा पौत्राः शालासम्बन्धिनस्तथा येन एतान् हन्तुमिच्छामि गणतोऽपि मधुसूदनः अभित्रैलोक्यराज्यस्य हेतोः किन्नु महीकृते निहत्य दार्थराष्ट्रान् नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रव्येतस्मान् हत्वैतानादतायिनः तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्ध्यद्वान् स्वजनं हि वदनं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रत्रोगे च पादवम् कथं नज्ञेयमस्माभिः पापात्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिजनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्म्योऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रतुष्यन्ति कुलस्त्रिय च स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णसंकरः संकरो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियाः दोषैरेतैकुलज्ञानां वर्णसंकरकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतौ वासः भवतीत्यनुशुश्रुम अहो बदमहत् पापं कर्तुं व्यवसिता वयं
यत्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यतिमा प्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रोरणे हन्युः तन्मे क्षेमतरं भवेत्। संजय उवाच एवमुक्त्वार्जुनः संख्ये रथोपस्थमुपाविशत् विसृज्य शशरं चापं शोकसंविघ्नमानसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः। ओम श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तथा कृपयाविष्टम् अश्नुपूर्णाकुलेक्षणं विषीदन्तमिदौ वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यं मास्मगमः पार्थ नैरत्यैयुपस्पत्यवते शुक्षुत्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदनः इक्षुभिः प्रतियोत्स्यामि पूजाः वरिसुदनः। गुरुन् गत्वा हि महानुभावान् श्रेयो भोक्तुं वैक्ष्यमपीकलोके हत्वार्थकामांस्तु गुरूनिहैव भुजीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः कदरन्नो गरीयः यत्वा जयेम यदि वा नो जयेयुः। यानेव हत्वा न जिजीविषामः देवस्थितः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यश्श्रेयस्यान्निश्चितं ब्रूहि तन्मे यश्श्रेयस्यान्निश्चितं ब्रूहि विशिष्यस्तेगं शाधिमान् त्वां प्रपन्नम् न हि प्रश्यामि ममापनुद्यात् यच्छोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमावसयन् राज्यं शूराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा
त्वा हृषीकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दं उक्त्वा दूष्णीं बभूवः तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदौ वचः श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश भाषसे गदासु न गदासूंश्च नानुशोषन्ति पण्डिताः न त्वेवाहं जातु नासं न त्वन्नेमे जाति जनाधिपाः न चैव न भविष्याम सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारै यौवनं जरा तथा देहान्तरप्राप्तिरसि तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखताः आगमापायिनो नित्याः तां स्थितिक्षस्व भारत यं हि न व्यथयन्त्यते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृद्धाय कल्पते नासतो विद्यते भावः न भावो विद्यते सतः उभयोरभिदृष्टान् अनन्तस्त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततम् विनाशमव्ययस्यास्य न कचित् कर्तुमर्हति अन्तवन्त इमे देहाः नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत येनो वेति हन्तारं यश्चैनं मन्यते हतम् उभौ द्वौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदा विनशिनं नित्यं य एनमजमव्ययं कथं स पुरुषः पार्थ गङ्गादयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि ज्ञानि नरे पराणि तथा शरीराणि विहाय जीर्णानि यन्यानि संयाति नवानि देहि नैनं चित्तं दिशस्त्राणि नैनं दगति भावकः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः अच्छेत्यो मयदाह्योः अक्लेद्यो शोष्येव च नित्यः सर्वगतस्थाणुः
अचलोऽयं स्नादनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेव विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि तस्मादपरिहार्येते न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमत्यानि भारत अव्यक्तनिधनाव्येव तत्र का परिदेवना आचार्यवत् पश्य कश्चिदेनम् आचार्यवद्वदिततैव चान्य आश्चर्यवश्चैनमन्यः शृणोति श्रुत्वाप्येन वेद न वेद वेद न चैव कश्चित् देहि नित्यमवत्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेश्य न विकम्पितुमर्हसि धर्म्याधियुद्धाश्रेयोऽन्यत् क्षत्रियस्य न विद्यते यस्तृच्छया शोभपन्तं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापं वाप्स्यसि अकीर्तिं चाभिभूतानि कथयिष्यन्ति देव्ययां संविदस्य चाकीर्ति मरणादतिरिच्यते भयात्रणाद् परदं वंस्यन्नेते त्वां महारथाः येषाञ्च त्वं बहुमतः भूत्वा यास्यसि लाघवम् अश्चाच्च वादांश्च बहून् वदिष्यन्ति तवाहिताः निघ्नन्तस्व समाध्यं ततो दुःखतरन्नु किं हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मात्तिष्ठ कौन्तेय युद्धाय कृत निश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि येषोऽधे विहिता सांख्ये बुद्धिर्योगे त्वमिमां शृणु बुद्धया युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह गुरुनन्दन
बहुशाखाह्यनन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पिता वाचं प्रवतन्त्यविभवष्यच्चित् वेदवादारता पार्थ नान्यतस्तीति वातिनः कामात्मानः स्वर्गपराग जन्म जन्म कर्म फलप्रदां क्रिया विशेष बहुला भोगैश्वर्यगतिं प्रति भोगैश्वर्य प्रसक्तानां तयापहृतश्चेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण विषया वेदाग निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् यावानर्थविभाने सर्वसम्बुद्धोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्तव कर्मणि योगस्थौ गुरुकर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धयो समो भूत्वा सम्मत्मयोग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरमन्विच्छ कृपाणः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृदुष्कृते तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयं यदा ते मोहकलिलं बुद्धिर्व्यदितष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्नाते यदा स्थास्यति निश्चला समधावचला बुद्धिः तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितिदहि किं प्रभाषेत किमासीत् व्रजेत किं श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिष्यते यः सर्वत्र नाभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता
प्रतिष्ठिता विषया विनिर्वर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परमं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विभश्चितः इन्द्रियाणि प्रमादीनि हरन्ति प्रसवं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगस्तेषु भजायते संगात् संज्ञायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागत्वे स्वीयमुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याहुषो बुद्धिष्प्रव्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चाययुक्तस्य भावना न चाभावयदः शान्तिः शान्तस्य कुतः सुखम् इन्द्रियाणां यदि चरतां यन्मनोनु विधीयते ततस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्माद्यस्य महाभावो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता यानि च सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यत्त्वत् तत्त्वत्कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् मां शरदि निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थितिस्वाद्यावन्तकालेऽपि ब्रह्मनिर्वाण मृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच
ध्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे ततेकौ वद निश्चित्य येन श्रेयोकमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानं कर्मयोगेन योगिना न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यासनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातुतिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते यस्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्मण्यो ह्यकर्मणः शरीरेऽत्राभिचते न प्रसिद्धयेत कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञा प्रजा सृष्ट्वा गुरुरोवाच प्रजापतिः अनेन प्रसविष्यत्वमवोत्स्विष्ट कामधुः देवान् भावयधानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यत इष्टान् भोगान् हि वेद वो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकल्बिषैः भुञ्जते देवद्वकौगं पौतगं पापाः ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्यसम्भवः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवो विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्त्यगदीयते अघायन्द्रियारामः मोघं पार्थ स जीवति यत्स्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः
तस्य कारण्यं विद्यते नैव तस्य कृतेनार्थ नाहृते नेह कश्चन न चास्य सर्वभूतेषु कच्चिदर्थव्यपाश्रय तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म प्रमाप्नोति पूरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यत् यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत् प्रमाणं कुरुदे लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तमवाप्तव्यं वर्तयेव च कर्मणि यदि ह्यन्न वर्तेयं जादु कर्मण्यतन्द्रितः मववर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वसः उद्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं संगरस्य च गर्तास्याम् उपहन्यामि मा प्रजाः सक्ता कर्मण्यविद्वांसः यथा कुर्वन्ति भारत कुर्यात् विद्वांस्तथा सक्तः चिकीर्षिर्लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोषये सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते तत्त्वविद्दु महाबाहो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेर्गुण मयि सर्वाणि कर्माणि सन्न्यस्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो नसियन्तः मुच्यन्ते तेऽपि कर्मभिः ये त्वेदतभ्यसूयन्तः नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः सदृशुञ्चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् दौहस्य परिपन्थिनौ
श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः। अर्जुन उवाच अत केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्न विवार्ष्णेय बलादिव नियोजितः। श्रीभगवानुवाच कामयश क्रोध येष राजो गुणः समुद्भवः महाशनो महापाप विद्धयेनमिह वैरिणम्। धूमेनाव्रियते वह्निः यदादर्शो मलेन च यतोऽल्भेनावृतो गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् तस्माद्वमिन्द्रियाण्याः परदर्शव पाप्मानं व्रजहि येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्योः इन्द्रियेभ्यः परमं मनः मनसस्तु परा बुद्धिः बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जगिशत्रुमहाभावो कामरूपं दुरासदम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः।